शुक्लप्रभामिश्रम् अतर्क्यम् त्रैपुरम् महः विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये वादयन्ति परानन्दे घण्टा देवम् प्रबोधयेत् कुर्यात् घण्टारवम् तत्र देवताह्वानलाञ्छनम् ॐ शुक्लाम्बरधरम् नमः अग्ने त्वम् पारयानव्यो अस्मान् स्वस्ति दुर्गाणि विश्वानाय शैलो विश्वानि नो दुर्गः जातवेदस्यन्धन्ननावादुरिकादिपर्षि अग्ने अग्निवन्मनसा गृहाणा मातम् बाध्यविदातनोला खड्गधारिण्युभौ स्कन्धौ बाहू मे वज्रधारिणी हस्तया दण्डिनी रक्षेत् दन्तिकाशाङ्गुली तथा शूलेश्वरी रक्षेत् कुक्षौ रक्षेत् नरेश्वरी तना रक्षेन्महालक्ष्मी मनःशोकविनाशिनी हृदयं ललिता देवी उदरं शूलधारिणी नाभावशकामिनी रक्षेत् गुह्यम् गुह्येश्वरी तथा सत्यां भगवती रक्षेत् रूपम् देहि दयम् देहि यशो देहि दृशो देहि हिमाचलसुतानाथ संस्तुते परमेश्वरी रूपम् देहि दयम् देहि यशो देहि दृशो देहि सुरासुरशिरोरत्ननिधृष्टचरणेऽम्बिके रूपम् देहि दयम् देहि यशो देहि दृशो देहि इंद्राणी वदसद्भावपूजिते परमेश्वरी रूपम् देहि दयम् देहि यशो देहि दृशो देहि ॐ नमः हंसः ह्रीं क्लीं ॐ नमः हंसः ह्रीं क्लीं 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 ऐं नमः हंसः ह्रीं क्लीं ॐ नमः हंसः ह्रीं क्लीं ॐ नमः हंसः ह्रीं क्लीं ॐ नमः हंसः ह्रीं क्लीं नमः हंसः ह्रीं क्लीं ॐ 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 नमः हंसः ह्रीं क्लीं दक्षिणायै नमः ऋतये नमः क्लीं प्रतीक्ष्यै नमः क्लीं वायव्यै नमः ॐ चामुण्डायै उदीक्ष्यै नमः विच्चे ईशान्यै नमः ॐ ह्रीं क्लीं चामुण्डायै विच्चे ऊर्ध्वायै नमः ॐ ह्रीं क्लीं चामुण्डायै विच्चे भूम्यै नमः अथ ध्यानम् खड्गम् चक्रगदेषु चालपरिधान् शूलम् भुषुण्डीम् शिरः रङ्गं सन्तरतीं करैः त्रिनयनां सर्वाङ्गभूषावृता लीलाश्मद्विमास्यवादशकान् सेवे महाकालिका रामस्तौ स्वपिते हरौ कमलजो हन्तुम् मधुं कैटभम् अक्षस्रक्परशङ्करेषु कुलिशम् पद्मम् धनुष्पन्दिका या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु चेतनैकविधीयते नमस्तस्यै नमो नमः या देवी सर्वभूतेषु चेतनैकविधीयते नमस्तस्यै नमो नमः या देवी सर्वभूतेषु चेतनैकविधीयते नमस्तस्यै नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै नमो नमः